यदस्तस्मा अजायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो हजग्निरे तस्माद् यदस्तस्मा अजायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो हजग्निरे तस्माद् यदस्तस्मा अजायत यत्परशंविदधः कथिदाव्य कल्पयन् मुखं किमस्य गावो गावोरोपादा उच्चैते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः ओम निरन्यवर्णां हरिणीं स्वर्णरत्नस्रजां चन्द्रामिरन्मयीं लक्ष्मीं जातवेदो ममावह ताममावह जातवेदो लक्ष्मीमनभगामिनीं यस्यामिरण्यं विन्देयं गामश्वं पुरुषानहं तत्परशंविदहो निल्वल्गोल् गामश्वं पुरुषानहमसि चतुर्सागर पर्यन्तं ओ ब्राह्मण शुभमन्तु नित्यं गौतमस्य गोत्रोद्भवायां स्वर्णाय महाराज वर्म शर्मणः नौप्रीं पुत्रीं जनक महाराज वर्मणः पुत्रीं सीतादेवी नाम्नीं कन्यादान